श्री श्यामला श्रीश्यामलास्तोत्रं जय माता विशालाक्षी जय संगीत जयसङ्गीतमातृके जय मातङ्गीचण्डाली गृहीतमधुपात्रके नमस्तेस्तु महादेवी नमो भगवतीश्वरी नमस्तेस्तु नमस्तेऽस्तु जगन्मातार् जयशङ्करवल्लभे जय, जय त्वं श्यामले देवी शुकश्यामे नमोऽस्तु ते महाश्यामे महारामे जय सर्वमनोहरे जय नीलोत्पलप्रख्ये जय सर्ववशङ्करी जय त्वाजात्वसंस्तुत्ये लघुश्यामे नमोस्तुते नमो नमस्ते रक्ताक्षी जय त्वं मदशालिनी जय मातर्महालक्ष्मी वागीश्वरी नमोस्तु ते नम इन्द्रादिसंस्तुत्ये नमो ब्रह्मादिपूजिते नमो मरकतप्रख्ये शङ्कुण्डलशोभिते जय त्वं जगदीशानि लोकमोहिनिते नमः नमस्तेस्तु महाकृष्णे नमो विश्वेश्ववल्लभे महेश्वरी नमस्तेस्तु नीलाम्बरसमन्विते नमः कल्याणी कृष्णाङ्गि नमस्ते परमेश्वरी महादेवप्रियकरी नमः सर्ववशङ्करी महासौभाग्यदेनॄणं कदम्बवनवासिनी जयसङ्गीतरसिके वीणाहस्ते नमोऽस्तुते जनमोहिनि वन्दे त्वां ब्रह्मविष्णुशिवात्मिके वाग्वादिनी नमस्तुभ्यं सर्वविद्याप्रदे नमः नमस्ते कुलदेवेशी नमो नारीवशङ्करी अणिमादिगुणाधारे जयनीलाद्रिसन्निभे शङ्खपद्मादिसंयुक्ते सिद्धिदे त्वां भजाम्यहं जय त्वं वरभूषाङ्गी वराङ्गीं त्वां भजाम्यहम् देवीं वन्दे योगिवन्दे जयलोकवशङ्करी सर्वालङ्कारसंयुक्ते नमस्तुभ्यं निधीश्वरी सर्गपालनसंहारहेतुभूते सनातनी जय मातङ्गतनये जय नीलोत्पलप्रभे भजे शक्रादिवन्द्ये त्वां जय त्वं भुवनेश्वरी जयत्वं सर्वभक्तानां सकलाभीष्टदायिनी जयत्वं सर्वभद्राङ्गी भक्तशुभविनाशिनी नमस्तुभ्यं सिद्धलक्ष्मी नमोऽस्तुते ब्रह्मविष्णुशिवस्तुत्ये भक्तानां सर्वकामदे मातङ्गीश्वरवन्दे त्वां प्रसीद मम सर्वदा इत्येतत् श्यामला स्तोत्रम् सर्वकामसंवृद्धिदम् शुद्धात्मा प्रजपेद्यस्तु नित्यमेकाग्रमानसः स लभेत् सकलान् कामान् वशीकुर्याज्जगत्रयम् शीघ्रं दासा भवन्त्यस्य देवा योगीश्वरादयः रम्भोर्वश्याब्द्यप्सरसामव्ययो मदनो भवेत् नृपाश्च मर्त्या सर्वे स्या सदा दासा भवन्ति लवेदष्टगुणैश्वर्यं दारिद्र्येण विमुच्यते शङ्खादिनिदयो द्वास्ता सान्निध्यं पर्युपासते व्याचष्टे सर्वशास्त्राणि सर्वविद्यानिधिर्भवेत् विमुक्तः सकलापद्भिः लभेत्सम्पत्तिमुत्तमां महापापोपपापैघैः सशीघ्रम् उच्यते नरः जातिस्मरत्वमाप्नोति ब्रह्मज्ञानमनुत्तमं सदाशिवत्वमाप्नोति सोऽं तेनाप्रचारणा इति श्रीश्यामलास्तोत्रम्